श्री गणेशाय नमः। अथ श्री संकष्टहरणं गणेशाष्टकम्। ओम ओम ओंकार रूपं त्रिहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयामि। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्ततुण्डं क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति दधति मुनिमुखं कामधेन्वा निसेव्यम् धम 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीया तुम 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 तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिलल् लोलमत्तालिमालम् ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौंकारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डम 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनार्थं जपति मुनिवरो बाह्यमाभ्यन्तरं च होम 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा होम फट नमोऽन्तैष्ठट ठट सहितैः पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धरमी सम्प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वाश्वतेजश्चतुस्रं मध्यं हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपति पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसत् गीतवादित्रनादैः राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः पुत्र्याः पुत्र्यः पवित्रा रणभुवि विजयी द्यूतवाद्येऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः। अथ श्री शिवगौरी स्तोत्रम्। श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रीनिपाशपाणये
उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। पञ्चशिखोच्चमञ्च निकटे चक्रासनाध्यासिनी सौन्दर्यस्य महिं नवाब्दवयसां गौरीं कुलालापिनी माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनी बालां श्रीललिताम्बिका दुहितरां लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तम् इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीगणपति शिवगौरी देव्यार्पणमस्तु। अथ श्री संकष्टहरणं गणेशाष्टकम्। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो
व्यापकं चिन्तयामि। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्ततुण्डं क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति दधति मुनिमुखं कामधेन्वा निसेव्यं धम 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीया तुम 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 तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिलल् लोलमत्तालिमालं ह्रीं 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 कारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनार्थं जपति मुनिवरो बाह्यमाभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तैष्ठट ठट सहितैः पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धरमी सम्प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्यं हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपति पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसद् गीतवादित्रनादैः राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः पुत्र्याः पुत्र्यः पवित्रा रणभुवि विजयी द्यूतवाद्येऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः अथ श्री शिवगौरी स्तोत्रम् श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रीनिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महिम्नवाब्दवयसां गौरीं कुलालापिनीं माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं
बालां श्रीललिताम्बिका दुहितरां लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्याद् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरम् भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्व गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीगणपति शिवगौरी देव्यार्पणमस्तु। अथ श्री संकष्टहरणं गणेशाष्टकम्। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयामि। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्ततुण्डं क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति दधति मुनिमुखं कामधेन्वा निसेव्यं धम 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीया
तुं तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लींकारनाथं गलितमदमिलल् लोलमत्तालिमालाम् ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बम् लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनार्थं जपति मुनिवरो बाह्यमाभ्यन्तरं च होम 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा होम फट् नमोऽन्तैष्ठट ठट सहितैः पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धरमी सम्प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वाश्वतेजश्चतुस्रं मध्यं हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपति पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसत् गीतवादित्रनादैः राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः पुत्र्याः पुत्र्यः पवित्रा रणभुवि विजयी द्यूतवाद्येऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः अथ श्री शिवगौरी स्तोत्रम् श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रीनिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसां गौरीं कुलालापिनीं माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरां लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं
सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्राम् नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्व गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीगणपति शिवगौरी देव्यार्पणमस्तु। अथ श्री संकष्टहरणं गणेशाष्टकम्। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयामि। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्ततुण्डं क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति दधति मुनिमुखं कामधेन्वा निसेव्यं धम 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीयं तुम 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 तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिलल् लोलमत्तालिमालं ह्रीं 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 कारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां
शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनार्थं जपति मुनिवरो बाह्यमाभ्यन्तरं च होम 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा होम फट् नमोऽन्तैष्ठट ठट सहितैः पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धरमी सम्प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्यं हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपति पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसद् गीतवादित्रनादैः राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः पुत्र्याः पुत्र्यः पवित्रा रणभुवि विजयी द्यूतवाद्येऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः अथ श्री शिवगौरी स्तोत्रम् श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रीनिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महिम्नवाब्दवयसां गौरीं कुलालापिनीं माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां
स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभय वाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरम् भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्व गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीगणपति शिवगौरी देव्यार्पणमस्तु। अथ श्री संकष्टहरणं गणेशाष्टकम्। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयामि। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्ततुण्डं क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति दधति मुनिमुखं कामधेन्वा निसेव्यं धम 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीया तुम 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 तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिलल् लोलमत्तालिमालं ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौंकारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डम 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनार्थं जपति मुनिवरो बाह्यमाभ्यन्तरं च होम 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत् सर्पयज्ञोपवीतं
स्वाहा हों फट नमोऽन्तैष्ठट ठट सहितैः पल्लवैः सेव्यमानम् मन्त्राणां सप्तकोटिप्रगुणितमहिमा धरमी सम्प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रम् यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वाश्वतेजश्चतुस्रम् मध्यं हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालम् तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपति पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसद् गीतवादित्रनादैः राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः पुत्र्याः पुत्र्यः पवित्रा रणभुवि विजयी द्यूतवाद्येऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः अथ श्री शिवगौरी स्तोत्रम् श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रीनिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसां गौरीं कुलालापिनीं माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरां लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं
श्रीनिपाशाभय वाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तम् इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरम् भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्व गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीगणपति शिवगौरी देव्यार्पणमस्तु। अथ श्री संकष्टहरणं गणेशाष्टकम्। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयामि। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्ततुण्डं क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति दधति मुनिमुखं कामधेन्वा निसेव्यं धम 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीयं तुम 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 तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिलल् लोलमत्तालिमालं ह्रीं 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 कारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनार्थं जपति मुनिवरो बाह्यमाभ्यन्तरं च होम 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा होम फट नमोऽन्तैष्ठट ठट सहितैः पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धरमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वाश्वतेजश्चतुस्रं मध्यं हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे
अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालम् तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपति पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसद् गीतवादित्रनादैः राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः पुत्र्याः पुत्र्यः पवित्रा रणभुवि विजयी द्यूतवाद्येऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः। अथ श्री शिवगौरी स्तोत्रम्। श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रीनिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसां गौरीं कुलालापिनीं माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने
जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तम् इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरम् भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्व गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री गणपति शिव गौरी देव्यार्पणमस्तु। अथ श्री संकष्टहरणं गणेशाष्टकम्। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयामि। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्ततुण्डं क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति दधति मुनिमुखं कामधेन्वा निसेव्यम् धम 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीया तुम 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 तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिलल् लोलमत्तालिमालम् ह्रीं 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 कारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यम् डम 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनार्थं जपति मुनिवरो बाह्यमाभ्यन्तरं च होम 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा होम फट नमोऽन्तैष्ठट ठट सहितैः पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धरमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वाश्वतेजश्चतुस्रं मध्यं होङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपति पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसत् गीतवादित्रनादैः
राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः पुत्र्याः पुत्र्यः पवित्रा रणभुवि विजयी द्यूतवाद्येऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः। अथ श्री शिवगौरी स्तोत्रम्। श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रीनिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महिम्नवाब्दवयसां गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरां लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्याद् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभय वाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं
ज्ञानयोगनिधिं विश्व गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री गणपति शिव गौरी देव्यार्पणमस्तु। अथ श्री संकष्टहरणं गणेशाष्टकम्। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयामि। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्ततुण्डं क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति दधति मुनिमुखं कामधेन्वा निसेव्यं धम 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीयं तुम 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 तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिलल् लोलमत्तालिमालं ह्रीं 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 कारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौंकारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डम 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनार्थं जपति मुनिवरो बाह्यमाभ्यन्तरं च होम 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा होम फट नमोऽन्तैष्ठट ठट सहितैः पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धरमी सम्प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्यं होङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपति पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसत् गीतवादित्रनादैः राजानस्तस्य भृत्या इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः पुत्र्याः पुत्र्यः पवित्रा रणभुवि विजयी द्यूतवाद्येऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः। अथ श्री शिवगौरी स्तोत्रम्। श्रीनिपाशपुष्पसरपुण्ड्रचापकैः
करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसां गौरीं कुलालापिनी माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनी बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्व गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीगणपति शिव गौरी देव्यार्पणमस्तु।